श्री आदित्यस्तोत्रम्। नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक् पीडा च दुस्समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता वेदाङ्गो वेदवाहनः। हरिदश्चिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविस्वानादिदेवेशि देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स संशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जम्। श्री नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक् पीडा च दुस्समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता। वेदाङ्गो वेदवाहनः। हरिदर्शिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविस्वानादिदेवेशि देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते ससंशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जं। नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक्। पीडा च दुस्समाराजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता वेदाङ्गो वेदवाहनः। हरिदर्शिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविस्वानादिदेवेशी देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स संशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जं। नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक्। पीडा च दुस्समाराजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता वेदाङ्गो वेदवाहनः। हरिदश्चिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविस्वानादिदेवेशी देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स संशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जं। नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक्। पीडा च दुस्समा राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता वेदाङ्गो वेदवाहनः। हरिदश्चिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविश्वानादिदेवेश देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स संशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जम्। नवग्रहाणां सर्वेषां सूर्यदीनां पृथक् पृथक् पीडा च दुस्समाराजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रविः। भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावशु वेदकर्ता वेदाङ्गो वेदवाहनः। हरिदर्शिकालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मनिबोधको भानु भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः। जगन्नाथो रवीन्द्राक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमसङ्कासो भास्वानिदितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा सर्वनेत्रो विकर्तनः। मार्तण्डो मिहिरः सुरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मि स्त्रणिर्भर्गवा वानभक्तवत्सलः। विविश्वानादिदेवेशि देवदेवो दिवाकरः। धन्वन्तरिव्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। इन्द्रनलो यमश्चैव नैऋतो वरुणो नीलः। त्रिदिशान इन्द्रुश्च भौमः सौम्यो गुरुः कविः। सौरिविन्धुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायिप्रदायकः। य एतन्मिभिर्मत्यो भक्त्या स्तोति दिवाकरः। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स संशयः। रविवारे पठेदस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुञ्जम्। श्री आदित्यस्तोत्रं सम्पूर्णम्।